श्रीमन्नारायणीयम् दशकम् 10 वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्निमतिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थ विधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत्ससर्जमनसा सनकं सनन्दं भूयत्सनातनमुनिं च सनत्कुमारं त्रेत्ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत्प्रकोपमुदितम् प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रम् विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरम् तम् रुद्राभिदृष्टभयदा कृतिरुद्रसङ्घ सम्पूर्यमाणभुवनत्रयभीतचेताः मामा प्रजासृजस्तपश्चरमङ्गलायेत्याचष्टतम् कमलभोर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमम् च वाणीम् विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्धयन्स्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीहरये नमः।